कृष्णं वन्दे मन्थपाशधरम् दिव्यार्भकाकृतिम् शिखाबन्धत्रयोपेतम् भैष्मीमध्वकरार्चितम् यत्र योगेश्वरः कृष्णः यत्र पार्थो धनुर्धरः तत्र श्रीः विजयो भूतिः ध्रुवानीतिर्मतिर्मम। हरये नमः। श्रीकृष्णाय नमः। नक्षत्राणि इदानीं पुनः उच्यते। निरूप्याह्निककर्माणि ततः षोडशकर्मणाम् निर्णयः कथ्यते सम्यक् कृष्णाचार्येण धीमता। ऋतुकाले यदि स्त्रीणाम् गमनम् क्रियते शास्त्रोक्तरीत्या तर्हि सत्पुत्रादीनाम् जननम् भवति। अन्यथा अंगवैकल्ययुक्तपुत्राणाम् जननम् भवति, बुद्धिमान्द्यपुत्राणाम् जननम् भवति। अतः निषिद्धदिनेषु स्त्रीणाम् समागमनम् न करणीयम् इत्यादिकम् सर्वम् उक्तम्। इदानीम् पुनः निषिद्धानि नक्षत्राणि कानि? वारदिनादीनि इदानीम् उच्यन्ते। नक्षत्राणि निषिद्धानि राशिवारदिनानि च वर्जयित्वा निषिद्धानि ऋतुकाले स्त्रियं व्रजेत् इति लिखितम्। अतः ऋतुकाले स्त्रियं व्रजेत्, परन्तु निषिद्ध नक्षत्रं भवति, निषिद्ध राशिर्भवति, निषिद्ध वासरः भवति। तत्सर्वं विहाय उत्तम नक्षत्रे, उत्तम राशौ, उत्तम वारे च ऋतुकाले स्त्रीणां समागमनं करणीयम्। एतस्मिन् विषये दक्षः वदति। दक्षः किं वदति इति चेत् अष्टमी द्वितीयं पर्वद्वितयम् अत्र दक्षः वर्जयित्वा मखां मूलं सार्पं पौष्णं तथाश्विनीं ज्येष्ठाञ्च त्रीणि पूर्वाणि वर्जयित्वा तु जन्मभम्। अष्टमी द्वितयं पर्वद्वितयं वै चतुर्दशीं श्राद्धकालञ्च संक्रान्ति दोषं त्यक्त्वा निजां व्रजेत् अथवा निशिव्रजेत् इति पाठः। अत्र किमुच्यते? दक्षः मखानक्षत्रं, मूलानक्षत्रं, सर्पदेवताकनक्षत्रं वर्तते, आश्लेषा नक्षत्रम्, एवं पूषनक्षत्रं, पूषदेवताक रेवती नक्षत्रम्, अश्विनी, ज्येष्ठा, पूर्वफल्गुनी, पूर्वाषाढा, पूर्वाभाद्रा इति नक्षत्रत्रयम्, एवं जन्मनक्षत्रम्। एतत् सर्वं विहाय ऋतुकाले स्त्रीणां गमनं करणीयम् इत्युच्यते। अतः तत्पूर्वं नक्षत्रस्य पञ्चाङ्गं दृष्ट्वा नक्षत्रं किं वर्तते इति ज्ञातव्यं भवति। अनन्तरम् इदानीं नक्षत्राणि कथितानि, निषिद्धनक्षत्राणि कथितानि। अनन्तरं पुनः शुक्लपक्षः कृष्णपक्षः इति द्वौ पक्षौ वर्तेते। तत्रापि शुक्लपक्षे कृष्णपक्षे च अष्टम्यां पुनः न भवेत्। अष्टमी निषिद्धा, पूर्णिमा, अमावास्या, चतुर्दशी, एवं गृहे यत् श्राद्धदिनम् इति भवति तद्दिनं निषिद्धम्। संक्रान्तिकालः, मकरसंक्रान्तिः, मेषसंक्रान्तिः इति संक्रान्तिदिनम् इत्युच्यते। तद्दिनं वर्जयित्वा रात्रौ पुनः स्वस्त्री समागमम् ऋतुकाले करणीयम् इति उच्यते।
अनन्तरं पुनः पर्वद्वयेपि अमावास्यायां पूर्णिमायां यद्यपि तदानीमेव ऋतुकालः कदाचित् स्यान्नाम परन्तु स्त्रीगमनं निषिद्धम् तथा च श्रुतिः एव वदति नामावास्यायां च पौर्णमास्यां च स्त्रियम् उपेयात् यद्युपेयात् निरिन्द्रियः स्यात् इति। अतः अमावास्यायां नामावास्यायां च इति अन्यापि श्रुतिर्वर्तते। अमावास्यादिने पूर्णिमादिने स्त्रीसमागमं न करणीयम्। यदि स्त्रीसंगमः यदि क्रियते हरि ओम् आगमिष्यामि। भवतः ध्वनिः श्रूयते मया, किन्तु मुकुन्दं विद्युत् गतवान्, अतः सः न अत्र अस्ति। सः टेलिफोन् कृतवान्, सः आगमिष्यति। प्रणाम आचार्य। आचार्य, भवतां ध्वनिः न श्रूयते। भवतां ध्वनिः न श्रूयते अस्माभिः। हरे कृष्णा। इदानीं श्रूयते? मुकुन्द, म्यूट् मध्ये स्थापयतु। श्रूयते? श्रूयते। आम् आचार्य, श्रूयते। एवम् एवञ्च यद्युपेयात् निरिन्द्रियः स्यात् इति उक्तम्। अतः पर्वकालेषु स्त्रीगमनं यदि क्रियते तर्हि पुरुषः एव निर्वीर्यो भवति इति उच्यते। अतः उत्तरत्र पुरुषस्य निर्वीर्यता स्यात्। अतः पर्वकालेषु स्त्रीसमागमः न भवेत्। अतः अमावास्या भवतु पूर्णिमा भवतु, पूर्णिमायां चन्द्रः आकाशे प्रकाशते भवतु नाम अस्माकं का हानिः इति न चिन्तनीयम्। अस्माकं प्राक्तनैः किं कृतम् एतत् सर्वम् आलोच्य अत्र अस्माकं देहे याः नाड्यः वर्तन्ते, यानि इन्द्रियाणि वर्तन्ते, सप्तधातवः ये सन्ति सर्वेपि वातावरणं स्वीकृत्य प्रतिस्पन्दनं कुर्वन्ति। अतः अस्माकं तद्दिने काचित् हानिः भवेत्। अत एव स्त्रीगमनं यदि क्रियते तर्हि पुरुषः निर्वीर्यो भवति इति उच्यते। अनन्तरं पुनः उच्यते दिवारतिनिषेधे आथर्वणी श्रुतिः प्राणावायेते प्रस्कन्दन्ति ये दिवारत्या संयुज्यन्ते ब्रह्मचर्यमेव यद्रात्रौ स्त्रिया संयुज्यन्ते इति वर्तते। आथर्वणी श्रुतिः एवं वदति यः पुरुषः
आनन्दार्थं दिवाकाले स्त्री समागमं करोति तस्य प्राणाः एव उत्क्रामन्ति इति उच्यते। अर्थात् तस्य आयुः कारणीभूतं यत् प्राणं वर्तते तत् हृदयात् बहिर्गतमिव आभाति। अर्थात् बहिरागच्छदिव वेदना भवति, अतः मास्तु इत्युच्यते। अतः दिवाकाले स्त्री संभोगः निषिद्धः। वारादिनिषेधः ज्योतिषशास्त्रे द्रष्टव्यः। कस्मिन् वारे स्त्री समागमः न भवेत् इति मंगलवासरे मंदवासरे इत्यादिकम् उच्यते, तत् पुनः ज्योतिषशास्त्रे द्रष्टव्यः इति उक्तम्। अनन्तरं शयने वर्जनीयानि स्थानानि आह मृकण्डजुः। मृकण्ड एतत् सर्वं कृतं किल एकवारम्? अभूत् वा एतत्? अभूत् आचार्य। आचार्य पूर्वस्मिन् कक्षायाम् हा अभूत्। कियत् एतत् पर्यन्तं नाकाश सर्वशून्ये च स्वपेत् चैतद्रुमेत् इति। उत्तरत्र वद। वर्जनीयां स्त्रियं प्राह व्यासस्तु भगवान् मुनिः। नास्नातां तु स्त्रियं गच्छेन्नातुरां नरजस्वलां। नोपेयात् गर्भिणीं नारीं दीर्घम् आयुर्जिजीविषुः। नानिष्टां न प्रकुपितां नाप्रशस्तां नरोगिणीं। नादक्षिणां नान्यकामं नाकामां नान्योषितं। क्षुत्क्षामान्नातिभुक्तां वा स्वयं च एतैर्गुणैर्युतः। स्नातः स्रग्गन्धधृक् प्रीतः व्यवायां पुरुषो व्रजेत्। भगवान् वेदव्यासः एतत् सर्वम् एवं वदति। समागमस्य अयोग्या स्त्री का इति इदानीम् उच्यते। अस्नातां न गच्छेत्, रोगपीडितां रजस्वलां स्त्रीं न गच्छेत्। अनन्तरं सरे अनन्तरं यः दीर्घायुषम् इच्छति पुरुषः, सः पुरुषः पूर्वोक्तप्रकारेण स्त्री समागमं न कुर्यात् इत्युच्यते। यदि अस्माभिः आलोच्यते किं भवति इति अस्माकं ज्ञानं न भवति। अस्नातां स्त्रियं यदि गच्छति कश्चित् पुरुषः तर्हि आयुषः क्षयो भवति। सर्वत्रापि अयं सम्बन्धः सूक्ष्मतरसम्बन्धः भवति, अस्माकं न ज्ञायते किमपि, तावदेव। एतत् समये किञ्चित् अहं वदामि। पूर्वकाले किमासीत्, 50 वर्षात् पूर्वमेव बेंगलूरुनगरे वा अन्यत्र नगरेषु तत्र इदानीं हेयर कटिंग सलून इति वर्तते। स्पा इति आगतम् इदानीं पुनः। परन्तु तत्र किं लिखितमासीत् बोर्ड मध्ये इति ज्ञातं वा? आयुष्कर्मालयः इति लिखितं पूर्वम्। आयुष्कर्मालयः इति लिखितं। यतः आयुषः तथा केशानाञ्च कश्चन सम्बन्धो वर्तते। यदा कदा अस्माकम् इच्छा भवति तदा केशस्य कर्तनं न भवेत्। यदि केशस्य कर्तनं भवति तर्हि आयुषः क्षयो भवति इति शास्त्रेषु उच्यते। अतः बोर्ड मध्ये पूर्वम् आयुष्कर्मालय इत्येव लिखितमासीत्। अतः पर्वदिनेषु मंगलवासरे तथा शनिवासरे च आयुष्कर्मालयस्य अर्थात् तादृश आपणस्य च उद्घाटनमेव न कुर्वन्ति स्म।
सर्वत्र विरामदिनं तद्दिनं विरामदिनम् आसीत् पूर्वम् इदानीं तथा नास्ति इदानीमपि शास्त्रेषु किम् उच्यते सोमवासरे यदि केशानां कर्तनं क्रियते तर्हि 3 मासपर्यन्तम् आयुषः वृद्धिः अनन्तरं बुधवासरे पुनः चतुर्मासात्मक आयुषः वृद्धिः गुरुवासरे पुनः 5 मासात्मक आयुषः वृद्धिर्भवति अस्माकं शुक्रवासरे यदि क्रियते तर्हि 6 मासपर्यन्तम् आयुषः वृद्धिर्भवति इति लिखितम् अपि च यदि शनिवासरे क्रियते तर्हि आयुषः ह्रासः मंगलवासरे यदि क्रियते आयुषः ह्रासो भवति पर्वदिनेष्वपि न करणीयम् आयुषः ह्रासो भवति एवञ्च केशकर्तनस्य अस्माकम् आयुषश्च कः सम्बन्धः वर्तते इति बाह्यरूपेण न वयं प्रतिपादयितुं समर्थाः परन्तु अत्यन्तं सूक्ष्मतरः कश्चन सम्बन्धः तत्र भवत्येव स तु सम्बन्धः ज्ञानिभिः योगिभिः दृष्टः न केवलम् अनुमानितः अनुमितः किन्तु दृष्टः एव योग अभ्यासेन योगदृष्ट्या तैः तादृशसम्बन्धः प्रत्यक्षीकृतो भवति अतः तैः एवं न कुर्वन्तु इति दृष्ट्या सर्वं लिखितवन्तः इदानीं किं जायते अस्माकम् इति बुद्ध्या तदानीमेव कर्तनं कर्तुं गच्छन्ति आयुषः ह्रासो भवति इति उच्यते तद्वदेव इदानीमपि भगवान् साक्षात् व्यासः एव वदति या अयोग्या स्त्री वर्तते स्नानरहिता रोगपीडिता रजस्वला या स्त्री वर्तते तस्याः समागमं यदि करोति तर्हि पुरुषस्य आयुषः क्षीणता इति उच्यते अनन्तरं पुनः उच्यते यस्याः पत्न्याः अस्माकम् उपरि प्रीतिरेव न भवति अनन्तरं या कुपिता वर्तते या अप्रशस्ता वर्तते तादृशस्त्रीं न गच्छेत् इति वदन्ति या अस्माकं गृहकृत्येषु अनुकूला नास्ति अनन्तरं पुरुषस्य पुनः मनसः अनुकूलता यत्र न भवति या स्त्री अन्यपुरुषासक्ता वर्तते तां स्त्रीं न गच्छेत् इति उच्यते कदाचित् स्त्रीणां कामः एव न भवति तां स्त्रीं न गच्छेत् इति उच्यते यतः तस्य कामः एव नास्ति पुरुषस्य वर्तते यद्यपि सा पत्नी एव परन्तु कामः एव नास्ति तस्याः तां स्त्रीं न गच्छेत् इति उच्यते अपि च परस्त्रीणां दर्शनमपि निषिद्धम् इति उच्यते अर्थात् दर्शनम् इत्यस्य अर्थः कः प्रतिदिनं दर्शनं क्रियते एव सर्वासां स्त्रीणां दर्शनं कदाचित् भवत्येव सभासु मध्ये उपन्याससन्दर्भे अस्माकं भवत्येव अर्थात् दर्शनं न कुर्यात् इत्यस्य तद्दृष्ट्या कामदृष्ट्या दर्शनं न करणीयम् इत्यर्थः आचार्य अत्र अदक्षिणाम् इति उक्ते किमर्थम् अत्र वर्तते अदक्षिणां नान्यकामाम् अदक्षिणां अन्यकामं तदे अन्यकामं नाम तदेव अन्यकामं नाम या स्त्री अदक्षिणाम् अदक्षिणाम् इति उक्ते किम् अदक्षिणां न अदक्षिणां वदामि
कुत्र वर्तते एकनिमिषः यम् अदक्षिणां नाम अत्र नादक्षिणां नान्यकामं नाकामां नान्ययोचितम् इति वर्तते दक्षिणा नाम किम् दक्षिणा नाम या स्त्री अस्माकं मनोनुकूला न भवति सा अदक्षिणा इत्युच्यते दक्षिणा नाम इनः इनः नाम पतिः इत्यर्थः दक्षे इनः यस्याः सा दक्षिणा इति भवति अर्थात् सर्वदा प्रीत्या वर्तुः अंके उपविशति कदाचित् पत्नी अर्थात् पतिम् अनुसृत्य एव कार्यं करोति सा इत्यर्थः अदक्षिणा इत्यस्य अर्थः कः पतिबुद्धिम् अनुसृत्य किमपि कार्यं न करोति पतिविरुद्धमेव कार्यं करोति सा अदक्षिणा भवति दक्षिणा का भवति अनुकूला या भवति सा दक्षिणा भवति या अननुकूला वर्तते सा अदक्षिणा इति उच्यते ताम् अदक्षिणां नान्यकामं नाकामां नान्ययोषितं तदेव उच्यते अनन्तरं न तद् न अकामाम् इत्यपि उक्तं न अन्ययोषितं परस्त्रीणां दर्शनमेव न करणीयम् इत्युक्तं दर्शनं न करणीयम् इत्यस्य अर्थः कः कामदृष्ट्या न द्रष्टव्यम् इत्युक्तते अनन्तरं या क्षुधा अत्यन्तम् आर्ता कृशा वर्तते स्त्री तस्याः स्त्रियः समागमः मास्तु अत्यन्तं भुक्ता काचित् स्त्री वर्तते तस्याः अपि समागमः मास्तु इति उच्यते एवं बहवः दोषाः उक्ताः इदानीं एते दोषाः कुत्र वर्तन्ते स्त्रीषु मध्ये यदि एते दोषाः भवन्ति तदानीं तादृशीं स्त्रीं न गन्तव्यम् इत्युक्तम् यदि पुरुषे एव एतादृशदोषाः भवन्ति चेत् किम् इति चेत् तदापि यदा पुरुषे एते दोषाः भवन्ति तर्हि सोऽपि स्त्रीभिः अयं पुरुषः त्याज्यः इत्युच्यते तस्य समागमनं स्त्रीभिः तस्य समागमः न भवेत् इत्युच्यते अतः सोऽपि अयोग्यो भवति पुरुषोऽपि अयोग्यो भवति अतः संभोगात् पूर्वं स्नानं कृत्वा अनन्तरं पुष्पमालां धृत्वा गन्धादीन् सर्वान् अनुलिप्य मनसि भगवन्तं चिन्तयन् सद्गुणपुरुषः सद्गुणयुक्तां स्त्रीं प्रीत्या गच्छेत् अयं ग्राम्यधर्मः इति उच्यते स्त्रीणां संभोगः इति वर्तते यः स तु धर्मः ग्राम्यधर्मः इत्युच्यते तदेव उच्यते स्नातः स्रक् गन्ध दृक् प्रीतः व्यवायां पुरुषो व्रजेत् इति वर्तते तदेव उच्यते पुरुषः व्यवायं पुरुषो व्रजेत् इत्युच्यते मैथुनं कुर्यात् व्यवायम् इत्यस्य स एव अर्थः स्त्रीसंभोगं कुर्यात् इत्यर्थः स्त्रीसंभोगस्य कृते संस्कृते ग्राम्यधर्मः इति शब्दः वर्तते इति भगवान् व्यासः उवाच ऋतुकालेष्वपि मनुः वर्ज्यानि दिनानि 6 ऋतुकालः वर्तते समीचीनं रजोदर्शनदिनात् 16 दिनपर्यन्तं स्त्रीणां स्वाभाविकरूपेण ऋतुकालः इत्युच्यते एतेषु 16 दिनेषु सज्जनः यः वर्तते सः प्रथम चतुः
रात्रिः समागमं प्रति न स्वीकरोति सज्जनः अयोग्यः स तु कालः इति मनुस्मृतौ पूर्वमेव उक्तमस्ति। अनन्तरम् उच्यते पुनः आरम्भे यानि 4 दिनानि वर्तन्ते तानि तु दिनानि समागमस्य न योग्यानि। अनन्तरम् 11 दिनं तथा 13 दिनम् इति यद्वर्तते तदपि स्त्री समागम योग्यं न भवति। एवञ्च 16 दिनेषु मध्ये आहत्य 6 दिनानि स्त्रीणां समागमनार्थम् अयोग्यानि इत्युच्यन्ते। अनन्तरं 10 दिनानि इदानीम् अवशिष्टानि इति उच्यते। तादृश 10 दिनेषु मध्ये पुनः निषिद्धं दिनं किम्, वारनक्षत्रादि निषिद्धं किं वर्तते इत्येतत् सर्वं पर्यालोच्य अनन्तरं यदि स्त्री समागमं करोति तर्हि तत्प्रशस्तं भवति इति उक्तम्। मनुरपि एवं षड्दिनानि वर्ज्यानि इति मनुरपि अवोचदेव। ऋतुकालेष्वपि मनुः वर्ज्यानि आह दिनानि 6 तासाम् आद्याः 4 आद्याः 4 निन्दित एकादशी तथा एकादश्याम् अत्र एकादश्याम् इत्यस्य अर्थद्वयं वर्तते। अस्माकं सम्प्रदाये एकादशी दिने न गन्तव्यम्, 12श्यां निषिद्धम्, 10मी दिने भोगः निषिद्धः इति वर्तते। दिनत्रयं विहाय इत्येव वर्तते। अत्र एकादशी इत्यस्य अर्थः कः? एकादशी इत्यस्य ऋतुकालमध्ये एकादशी या वर्तते तद्दिने समागमः मास्तु इति उच्यते। 13 दिने मास्तु। शेषाः स्युः प्रशस्ताः दशरात्रयः प्रशस्ताः शेषाः भवन्ति। अवशिष्टाः दशरात्रयः प्रशस्ताः, परन्तु तत्रापि नक्षत्रादिकं परिगणनीयम् इत्युच्यते। एतत् सर्वं कुतः इति चेत् यदि सत्पुत्रः अपेक्षितः स्यात् तर्हि एवं करणीयम् इति उच्यते। स्त्रीसङ्गमे चतुर्थेऽह्नि शुद्धिमिच्छन्ति केचन हारीतशङ्खलिखिता दक्ष आपस्तम्भपूरकः रजस्वला चतुर्थेऽह्नि स्नाता शुद्धिमवाप्नुयात्। एतत् सर्वम् अवश्यं ज्ञेयं भवति। यद्यपि 5 दिनपर्यन्तं स्त्रीणाम् अशुद्धिः इति उच्यते, परन्तु हारीतः शङ्खः लिखितः दक्षः आपस्तम्भः इत्यादयः धर्मशास्त्रकाराः किं वदन्ति इति चेत् चतुर्थे दिने दिनत्रयं वर्जयित्वा चतुर्थे दिने यदि अभ्यञ्जनं करोति, स्नानं करोति स्त्री, तर्हि तस्याः स्त्रियः तद्दिने स्नानशुद्धिः वर्तते इति। चतुर्थे दिने स्त्रीणां शुद्धिः इति उच्यते। यद्यपि तद्दिनेपि स्त्रीणां संभोगं कर्तुं शक्यते इति एतेषां मतम्। एतेषां तदेव उच्यते। हारीतनि दक्ष आपस्तम्भपूर्वकाः रजस्वला चतुर्थेऽह्नि स्नाता शुद्धिम् अवाप्नुयात् इति वदन्ति। याज्ञवल्क्यः, मनुः, व्यासः, देवलः इत्यादयः अन्ये ऋषिश्रेष्ठाः वर्तन्ते। याज्ञवल्क्यमनुव्यासदेवलाद्यस्तथा परे शुद्धिं चतुर्थे दिवसे नेच्छन्ति मुनिपुङ्गवाः। ब्रह्मचार्येव पर्वण्याद्याश्चतस्रश्च वर्जयेति। परन्तु याज्ञवल्क्यादयः किं वदन्ति ऋषिश्रेष्ठा इति चेत् चतुर्थे दिने स्त्रीणां शुद्धिर्न भवति, 5मे दिने स्त्रीणां शुद्धिः इति तेषाम् अभिप्रायः। अतः तद् नाङ्गीकुर्वन्ति। पूर्वोक्तं यद्वर्तते तद् नाङ्गीकुर्वन्ति। अपि च पर्वकालेष्वपि आरम्भिक
चतुर्रात्रिषु मध्ये स्त्री समागमः निषिद्धः सः ब्रह्मचारी एव यः स्त्री संभोगं न करोति सः अवश्यं ब्रह्मचारी एव भवति इति उच्यते। एवं कुतः उच्यते? कैश्चिद् ऋषिभिः तथा उक्तः। कैश्चिद् ऋषिभिः चतुर्थे हने शुद्धिः इति, कैश्चिद्भिः न शुद्धिः इति। कुतः एवम् उच्यते इति चेत् अत्र उच्यते विहितप्रतिषिद्धत्वात् विकल्पोऽत्र व्यवस्थया उदितानुदिते होमौ दृष्टान्तौ अत्र सम्मतौ रजसश्च निवृत्तौ हि चतुर्थ्यां विदिरिष्यते अनिवृत्तौ तु रजसः प्रतिषेधः परं मतः इति समीचीनम् उक्तम्। अतः हारीतशङ्कादीनां मतानुसारं चतुर्थे दिने रजस्वलायाः शुद्धिः इत्यस्य अर्थः कः इति चेत्, अपि च याज्ञवल्क्यादीनां मते चतुर्थे अन्निः शुद्धिः न भवति इति अर्थस्य अर्थः कः इति चेत् उभयत्रापि किञ्चित् कारणं वर्तते। एवं विधाने निषेधे च स्त्रीणां यः रजोदोषः वर्तते सः रजोदोषस्य शुद्धिः अपि च संगमयोग्यता इत्यस्मिन् विषये व्यवस्थितविकल्पा इति वर्तते। तादृशव्यवस्थितविकल्पम् आश्रयणीयम् इत्युच्यते। विकल्पः इदानीं चतुर्थे करणीयं वा, चतुर्थे शुद्धिर्भवति वा, पञ्चमे शुद्धिर्भवति वा इति विकल्पः भवति। अतः व्यवस्थितविभाषा इति उच्यते शास्त्रेषु। विकल्पः नाम विभाषा, व्यवस्थितविभाषा इति वर्तते। अस्य अर्थः कः? व्यवस्थितविभाषा इत्यस्य अर्थः कः इति चेत् किमुक्तं तत्र मीमांसाशास्त्रे किमुच्यते? उदिते होतव्यम् अनुदिते होतव्यम् इति वाक्यद्वयं वर्तते। यदा सूर्यस्य उदयः भवति तदनन्तरमेव होमः करणीयः इति वाक्यं वदति। अनुदिते होतव्यम् सूर्य उदयात् प्राक् होमः विधेयः इति अन्यद्वाक्यं वदति। एवञ्च अत्र एवं यदि विरुद्धरूपेण यद्युच्यते तर्हि विकल्पः इति ज्ञायते। उदिते वा कर्तव्यम् अनुदिते वा कर्तव्यम् इति विकल्पः भवति इति उदितहोमविधिः होमनिषेधः इति विकल्पः भवति इति अस्माभिः उच्यते। अर्थात् किम् उच्यते? इदानीम् अत्रापि एवमेव विकल्पः व्यवस्थितविकल्पः इति वर्तते। व्यवस्थितविकल्पं स्वीकुर्मः। अर्थात् स्त्री शुद्धा भवति वा न वा चतुर्थे अन्ये भवति। कदा भवति? यदि स्त्रीणां रजोदोषनिवृत्तिः तस्मिन्नेव दिने भवति, सा स्त्री एव जानाति, अन्येषां ज्ञानं न भवति। अतः रजोदोषनिवृत्तिः कासाञ्चित् स्त्रीणां रजोदोषनिवृत्तिः चतुर्थे अन्नि भवति, कासाञ्चित् स्त्रीणां पञ्चमे अन्नि भवति। अतः स्त्रीणामेव एतद् ज्ञायते। यदि स्त्री रजोदोषनिवृत्तिः चतुर्थे अन्नि स्त्रीणां भवति तर्हि सा स्त्री चतुर्थे अन्नि शुद्धा भवति। अन्या काचित् स्त्री पञ्चमे अन्नि यदि भवति तर्हि पञ्चमे अन्नि सा शुद्धा भवति इति
विभाषा स्वीक्रियते। यथा उदिते जुहोति अनुदितो जुहोति इत्यस्मिन् होमविषये तदानीं व्यवस्थितविभाषा अस्माभिः स्वीक्रियते। किमिति? केषाञ्चित् अधिकारिणां पुनः उदिते सति एव होमः करणीयः, केषाञ्चित् अधिकारिणां पुनः अनुदिते सति होमः करणीयः इति अधिकारिभेदेन उदितानुदित होमस्य यथा व्यवस्था क्रियते, व्यवस्थितविभाषां स्वीक्रियते, तथैव अत्रापि करणीयम् इति उक्तम्। अतः अधिकारिणः सन्ति, इदानीं ब्रह्मचारिणः यदि भवन्ति तर्हि उदयात् प्रागपि होमं कुर्वन्ति, गृहस्थाः यदि भवन्ति ते उदयानन्तरं होमं कुर्वन्ति। तत्रापि कः होमः, यज्ञः कः इति यज्ञविशेषम् आधृत्य उदिते करणीयम् अनुदिते करणीयम् इति निश्चयः क्रियते। अतः उभयवाक्यम् अपि सम्मतमेव, परस्परं निषेधः तत्र न वर्तते, परस्परं व्याघातः तत्र न दृश्यते। व्यवस्थितविभाषा इत्युच्यते। अधिकारिभेदेन होमस्य व्यवस्था अपि तत्र यथा कृता तद्वदेव स्त्रीणां मध्ये विभागः क्रियते। चतुर्थे अन्नी काचित् स्त्री शुद्धा भवति, पंचमे अन्नी काचित् स्त्री शुद्धा भवति इति व्यवस्थितविभाषां स्वीकृत्य उभयोरपि मतं समीचीनम् इत्यङ्गीकुर्मः। अत्र विहितप्रतिषिद्धत्वाद् विकल्पोऽत्र व्यवस्थया उदितानुदिते होमौ दृष्टान्तौ अत्र सम्मतौ रजसश्च निवृत्तौ हि चतुर्थ्यां विदिरिष्यते। तदेव यदि रजोदोषस्य निवृत्तिर्भवति तर्हि चतुर्थ्यां सा स्त्री शुद्धा भवति, समागमं कर्तुमपि शक्नोति। अनिवृत्तौ तु रजसः प्रतिषेधः परं मतः। अनन्तरम् अन्यस्य परस्मतः कः न करणीयं, न शुद्धिर्भवति इति। कुतः? रजसः अनिवृत्तौ तु रजोदोषस्य निवृत्तिः चतुर्थे दिने न सम्पन्ना, अतः तत्र प्रतिषेधः तेन ऋषिणा कृतः। तावदेव। अत्र दक्षः वदति अंतर्गत रजा सात् चेत् चतुर्थे दिवसे निशि पुत्रार्थी संविषेत्तान्तु कन्यार्थी पंचमे हनि चतुर्थे दिवसे रात्रौ रजो योन्यां हि दृश्यते मोहाद्यः संविषेन्नारीम् अन्त्यजागमनं चरेति। अस्मिन् विषये दक्षोऽपि वदति स्त्रीणां पुनः चतुर्थेऽन्नी यदि रजोदोषस्य निवृत्तिर्भवति, रजः अंतर्मुखं यदि भवति तर्हि सा शुद्धा भवति। चतुर्थे दिवसे रात्रौ यः पुत्रापेक्षी वर्तते समदिनं तत्, अतः पुत्रापेक्षी चतुर्थे अन्निः एव स्त्रीणां समागमं कर्तुं शक्नोति। रजोदोषस्य निवृत्तिः तेन च शुद्धा स्त्री तां स्त्रीं संगच्छेत् दोषो नास्ति। स्त्री संतानापेक्षी यदि वर्तते सः पुरुषः पंचमे दिने स्त्री समागमं कुर्यात्। चतुर्थे दिने स्त्रीणां गुह्यप्रदेशे कदाचित् रजोदोषस्य दर्शनं भवेत्। अतः पुरुषः मोहेन तां स्त्रीं न गच्छेत्। यदि गच्छति तर्हि चण्डालस्त्रीगमनस्य यत्पापं भवति तत्पापं भवति। रजोदर्शनकालेऽपि यदि स्त्रीं मोहात् कामात् पुरुषः गच्छति तर्हि चण्डालस्त्रीगमन प्रयुक्तं यत्पापम् उपलभ्यते अस्माकं तत्पापं भवति। स्वस्त्रीगमनेऽपि रजस्वलां यदि गच्छति तर्हि तत्पापं भवति इत्युच्यते।
अतः एकदिनं विहाय पञ्चमे दिने गच्छेत् इति अन्येषां ऋषीणाम् अभिप्रायः। एकमासे कदाचित् तथा न भवति, अन्यमासेऽपि तथैव भवति स्त्रीणामिति न भवति। तेषाम् आरोग्ये यदि व्यत्यासः भवति तर्हि रजोदर्शनकालोऽपि व्यत्यस्तो भवति इति इत्यादिकम् अस्माभिः ज्ञातव्यम्। गोबिलोऽपि एवं वदति, यदृतुम् अत्युपरतशोणित यत् ऋतुमत्युपरतशोणिता तदा संभवनकालः। यदा रजस्वला रजोदोष यस्याः रजस्वलायाः रजोदोष निवृत्तिर्भवति तदानीमेव पुत्रार्थम् अथवा पुत्र्याः कारणात् स्त्री समागमः भवेत् इति गोबिलः वदति। अतः एकां स्त्रीं स्वीकृत्य एनां स्त्रीं चतुर्थे दिने गच्छेत्, अन्यां स्त्रीं स्वीकृत्य एनां स्त्रीं पञ्चमे दिने गच्छेत् इति नास्माभिः निर्देष्टुं शक्यते। अतः स्त्रीणां समये स्त्रीणां विषये स्त्रीभिः साकं समालोच्य तेषां समागमनं करणीयम् इति तात्पर्यम्। तासामेव तज्ज्ञानं भवति इत्युच्यते। मनुरपि एतदेव अवोचत्, रजसि उपरते साध्वी स्नानेन स्त्री रजस्वला। स्त्रीणां रजोदोष निवृत्त्यनन्तरं यदा स्नानं करोति सा तदानीमेव सा साध्वी भवति, तस्या स्पर्शः युज्यते इत्युच्यते। साध्वी गर्भाधानादि विहित कर्म योग्या इति माधवीये व्याख्यातः। माधवीये ग्रन्थेऽपि एवमेव साध्वी इत्यस्य व्याख्यानं कृतम्। साध्वी इत्यस्य अर्थः कः? गर्भाधानादि विहित कर्मणां या स्त्री योग्या भवति सा साध्वी इत्युच्यते इति माधवीय व्याख्याने उक्तम्। मनुस्मृतिवचनेनापि एतदस्माकं ज्ञायते।